अथ श्रीप्रदोषस्तोत्राष्टकम्। ॐ सत्यं ब्रवीमि परलोकहितं ब्रवीमि सारं ब्रवीम्युपनिषद्हृदयं ब्रवीमि संसारमुल्बणमसारमवाप्य जन्तोः सारोऽयमीश्वरपदाम्बुरुहस्य सेवाम् येनार्चयन्ति गिरिशं समये प्रदोषे येनार्चितं शिवमपि प्रणमन्ति चान्ये। एतत् कथां श्रुतिपुटैर्न पिबन्ति मूढास्ते जन्म जन्मसु भवन्ति नरा दरिद्राः। एवै प्रदोषसमये परमेश्वरस्य कुर्वन्त्यनन्यमनसो घ्रिसरोजपूजाम् नित्यं प्रवेद्य धने धान्यकलत्रपुत्र सौभाग्यसम्पदधिकास्त इहैव लोके। कैलासशैलभुवने त्रिजगज्जनेत्रीं गौरीं निवेश्य कनकाचितरत्नपीठे नृत्यं विधातुममिवाञ्छति शूलपाणौ देवः प्रदोषसमये नु भजन्ति सर्वे। वाग्देवी धृतवल्लकी शतमुखो वेणुं दधत पद्मजस्थालोन्निधकरो रमा भगवती गेयप्रयोगान्विता। विष्णुः सान्द्रमृदङ्गवादनपटुर्देवा सामन्तास्थिताः सेवन्ते तमनो प्रदोषसमये देवं मृडानीपतिं गन्धर्वयक्षपतिगोरगसिद्ध्यसाध्यां वेद्याधरामरवराप्सरसां गणाश्च। एने त्रिलोकनिलयाः सह भूतवर्गाः प्राप्ते प्रदोषसमये हरिपार्श्वसंस्थाम्। अतः प्रदोषे शिव एक एव पूज्योऽथ नान्ये हरिपद्मजाद्याः। तस्मिन् महेशे विधिने ज्यमाने सर्वे प्रसीदन्ति सुराधिनाथ। एष ते तनयः पूर्वजन्मनि ब्राह्मणोत्तमः प्रतिग्रहैर्वयोनिर्नेन दानाद्यैषु कर्मभिः अतो दारिद्र्यमापन्नः पुत्रस्ते द्विजभामिनिः। दद्योषपरिहारार्थं शरणं यातु शङ्करं शरणं यातु शङ्करम्। ॐ सत्यं ब्रवीमि परलोकहितं ब्रवीमि सारं ब्रवीम्युपनिषद्हृदयं ब्रवीमि संसारमुल्बणमसारमवाप्य जन्तोः सारोऽयमीश्वरपदाम्बुरुहस्य सेवा। येनार्चयन्ते गिरिशं समये प्रदोषे येनार्चितं शिवमपि प्रणमन्ति चान्ये। एतत् कथां श्रुतिपुटैर्न पिबन्ति मूढास्ते जन्म जन्मसु भवन्ति नरा दरिद्राः। एवै प्रदोषसमये परमेश्वरस्य कुर्वन्त्यनन्यमनसो घ्रिसरोजपूजां नित्यं प्रवेद्य धने धान्यकलत्रपुत्र सौभाग्यसम्पदधिकास्तैहैव लोके। कैलासशैलभुवने त्रिजगज्जनेत्रीं गौरीं निवेश्य कनकाचितरत्नपीठे नृत्यं विधातुमविवाञ्छति शूलपाणौ देवः प्रदोषसमये नु भजन्ति सर्वे। वाग्देवी धृतवल्लकी शतमुखो वेणुं दधत पद्मजस्थालोन्निधकरो रमा भगवती गेया प्रगोन्विता।
विष्णुः सान्द्रमृदङ्गवादनपटुर्देवाः समन्ताः स्थिताः सेवन्ते तमनोप्रदोषसमये देवं मृडानीपतिम् गन्धर्वयक्षपतिगोरगसिद्ध्यसाध्या विद्याधरामरवराप्सरसां गणाश्च एने त्रिलोकनिलयाः सह भूतवर्गाः प्राप्ते प्रदोषसमये हरपार्श्वसंस्थाम् अतः प्रदोषे शिव एक एव पूज्यो धनान्ये हरिपद्मजाद्याम् तस्मिन् महेशे विधिने ज्यमाने सर्वे प्रसीदन्ति सुराधिनाथाः एष ते तनयः पूर्वजन्मनि ब्राह्मणोत्तमः प्रतिर्ग्रहेर्वयो निन्नेन दानाद्येषु कर्मभे अतो दारिद्र्यमापन्नः पुत्रस्ते द्विजभामिनी दद्योष परिहारार्थं शरणं यातु शङ्करं शरणं यातु शङ्करम् ॐ सत्यं ब्रवीमि परलोकहितं ब्रवीमि सारं ब्रवीम्युपनिषद्हृदयं ब्रवीमि संसारमुल्बणमसारमवाप्य जन्तो सारोऽयमीश्वरपदाम्बुरुहस्य सेवां येनार्चयन्ते गिरिशं समये प्रदोषे येनार्चितं शिवमपि प्रणमन्ति चान्ये एतत्कथां श्रुतिपुटैर्न पिबन्ति मूढास्ते जन्म जन्मसु भवन्ति नरा दरिद्राः ये वै प्रदोषसमये परमेश्वरस्यां कुर्वन्त्यनन्यमनसो घ्रिसरोजपूजां नित्यं प्रवेद्य धनधान्यकलत्रपुत्रो सौभाग्यसम्पदधिकास्तैहैव लोके कैलासशैलभुवने त्रिजगज्जनेत्रीं गौरीं निवेश कनकाचितरत्नपीठे नृत्यं विधातुमभिवाञ्छति शूलपाणौ देवाः प्रदोषसमये नु भजन्ति सर्वे वाग्देवी धृतवल्लकी शतमुखो वेणुं दधते पद्मजस्तालोन्निद्रकरो रमा भगवति गेयप्रयोगान्विता विष्णु सान्द्रमृदङ्गवादनपटुर्देवाः समन्ताः स्थिताः सेवन्ते तमनोप्रदोषसमये देवं मृडानीपतिम् गन्धर्वयक्षपतिगोरगसिद्धिसाध्या विद्याधरामरवराप्सरसां गणाश्च एने त्रिलोकनिलयाः सह भूतवर्गाः प्राप्ते प्रदोषसमये हरपार्श्वसंस्थाम् अतः प्रदोषे शिव एक एव पूज्यो दिनान्ये हरिपद्मजाद्यां तस्मिन् महेशे विधिने ज्यमाने सर्वे प्रसीदन्ति सुराधिनाथाः एष ते तनयः पूर्वजन्मनि ब्रह्मणोत्तमः प्रतिगृहेर्वयो निन्नेन दानाद्येषु कर्मभिः अतो दारिद्र्यमापन्नः पुत्रस्ते द्विजभामिनी दद्योष परिहारार्थं शरणं यातु शङ्करम् ॐ सत्यं ब्रवीमि परलोकहितं ब्रवीमि सारं ब्रवीम्युपनिषद्हृदयं ब्रवीमि संसारमुल्बणमसारमवाप्य जन्तोः सारोऽयमीश्वरपदाम्बुरुहस्य सेवाम् येनार्चयन्ते गिरिशं समये प्रदोषे येनार्चितं शिवमपि प्रणमन्ति चान्ये एतत् कथां श्रुतिपुटैर्न पिबन्ति मूढास्ते जन्म जन्मसु भवन्ति नरा दरिद्राः एवै प्रदोषसमये परमेश्वरस्य कुर्वन्त्यनन्यमनसो घ्रिसरोजपूजाम् नित्यं प्रवेद्य धनधान्यकलत्रपुत्र सौभाग्यसम्पदधिकास्त इहैव लोके
कैलासशैलभुवने त्रिजगज्जनेत्रीं गौरीं निवेश्य कनकाचितरत्नपीठे नृत्यं विधातुममिवाञ्छति शूलपाणौ देवः प्रदोषसमये नु भजन्ति सर्वे वाग्देवी धृतवल्ल्यकिशतमुखो वेणुं दधत पद्मजस्ताल्लोन्निधकरो रमा भगवती गेयप्रयोगान्विता विष्णोः सान्द्रमृदङ्गवादनपटुर्देवा सामन्तास्थिताः सेवन्ते तमनो प्रदोषसमये देवं मृडानीपतिं गन्धर्वयक्षपतिगोरगसिद्ध्यसाध्यां वेद्याधरामरवराप्सरसां गणाश्च एने त्रिलोकनिलयाः सह भूतवर्गाः प्राप्ते प्रदोषसमये हरिपार्श्वसंस्थाम् अतः प्रदोषे शिव एक एव पूज्योऽथ नान्ये हरिपद्मजाद्याः तस्मिन् महेशे विधिने ज्यमाने सर्वे प्रसीदन्ति सुराधिनाथ एष ते तनयः पूर्वजन्मनि ब्राह्मणोत्तमः प्रतिग्रहैर्वयोनिर्नेन दानाद्यैषु कर्मभिः अतो दारिद्र्यमापन्नः पुत्रस्ते द्विजभामिनिः दद्योषपरिहारार्थं शरणं यातु शङ्करं शरणं यातु शङ्करम् ॐ सत्यं ब्रवीमि परलोकहितं ब्रवीमि सारं ब्रवीम्युपनिषद्हृदयं ब्रवीमि संसारमुल्बणमसारमवाप्य जन्तोः सारोऽयमीश्वरपदाम्बुरुहस्य सेवा येनार्चयन्ते गिरिशं समये प्रदोषे येनार्चितं शिवमपि प्रणमन्ति चान्यम् एतत् कथां श्रुतिपुटैर्न पिबन्ति मूढास्ते जन्म जन्मसु भवन्ति नरादरिद्राम् एवै प्रदोषसमये परमेश्वरस्य कुर्वन्त्यनन्यमानुषो घ्रिसरोजपूजां नित्यं प्रवेद्य धनधान्यकलत्रपुत्र सौभाग्यसम्पदधिकास्तैहैव लोके कैलासशैलभुवने त्रिजगज्जनेत्रीं गौरीं निवेश्य कनकाचिद्रत्नपीठीं नृत्यं विधातुमविवाञ्छति शूलपाणौ देवाः प्रदोषसमये नु भजन्ति सर्वे वाग्देवी धृतवल्लकिशतमुखो वेणुं दधत पद्मजस्ताल्लोन्निधकरो रमा भगवती गेया प्रगोन्विता विष्णुः सान्द्रमृदङ्गवादनपटुर्देवाः समन्तास्थिताः सेवन्ते तमनो प्रदोषसमये देवं मृडानीपतिं गन्धर्वयक्षपतिगोरगसिद्ध्यसाध्या वेद्याधरामरवराप्सरसां गणाश्च एने त्रिलोकनिलयाः सह भूतवर्गाः प्राप्ते प्रदोषसमये हरिपार्श्वसंस्थाम् अतः प्रदोषे शिव एक एव पूज्योऽथ नान्ये हरिपद्मजाद्यां तस्मिन् महेशे विधिने ज्यमाने सर्वे प्रसीदन्ति सुराधिनाथ एष ते तनयः पूर्वजन्मनि ब्राह्मणोत्तमः प्रतिर्ग्रहैर्वयोनिर्नेन दानाद्येषु कर्मभिः अतो दारिद्र्यमापन्नः पुत्रस्ते द्विजभामिनी दद्योषपरिहारार्थं शरणं यातु शङ्करं शरणं यातु शङ्करम्
ॐ सत्यं ब्रवीमि परलोकहितं ब्रवीमि सारं ब्रवीम्युपनिषद्हृदयं ब्रवीमि संसारमुल्बलमसारमवाप्य जन्तो सारोऽयमीश्वरपदाम्बुरुहस्य सेवां येनार्चयन्ते गिरिशं समये प्रदोषे येनार्चितं शिवमपि प्रणवन्ति चान्ये एतत्कथां श्रुतिपुटैर्न पिबन्ति मूढास्ते जन्म जन्मसु भवन्ति नरा दरिद्रा ये वै प्रदोषसमये परमेश्वरस्यां कुर्वन्त्यनन्यमनसो घ्रिसरोजपूजां नित्यं प्रवेद्य धनधान्यकलत्रपुत्रो सौभाग्यसम्पदधिकास्तैहैव लोके कैलासशैलभुवने त्रिजगज्जनेत्रीं गौरीं निवेश्य कनकाचितरत्नपीठे नृत्यं विधातुमभिवाञ्छति शूलपाणौ देवाः प्रदोषसमये नु भजन्ति सर्वे वाग्देवी धृतवल्लकी शतमुखो वेणुं दधते पद्मजस्तालोन्निद्रकरो रमा भगवति गेयप्रयोगान्विता विष्णु सान्द्रमृदङ्गवादन पटुर देवाः सामन्ता स्थिता सेवन्ते तमनो प्रदोष समये देवं मृणानीपतिं गन्धर्वयक्षपते गौरगसिद्धिसाध्या विद्याधरमर्वराप्सरसां गणाश्च ये नेत्रिलोकनिलयः सह भूतवर्गाः प्राप्ति प्रदोष समये हरिपार्श्वसंस्थाम् अतः प्रदोषे शिव एक एव पूज्योऽथ नान्ये हरिपद्मजाद्यां तस्मिन् महेशे विधिने ज्यमाने सर्वे प्रसीदन्ति सुराधिनाथ एष ते तनयः पूर्वजन्मनि ब्रह्मणोत्तमः प्रतिगृहैर्वयो निन्नेन दानाद्येषु कर्मभि अतो दारिद्र्यमापन्नः पुत्रस्ते द्विजभामिनी दद्योष परिहारार्थं शरणं यातु शङ्करम् ॐ सत्यं ब्रवीमि परलोकहितं ब्रवीमि सारं ब्रवीम्युपनिषद्हृदयं ब्रवीमि संसारमुल्बलमसारमवाप्य जन्तोः सारोऽयमीश्वरपदाम्बुरुहस्य सेवां येनार्चयन्ते गिरिशं समये प्रदोषे येनार्चितं शिवमपि प्रणमन्ति चान्ये एतत् कथां श्रुतिपुटैर्न पिबन्ति मूढास्ते जन्म जन्मसु भवन्ति नरा दरिद्राः एवै प्रदोषसमये परमेश्वरस्य कुर्वन्त्यनन्यमनसो घ्रिसरोजपूजाम् नित्यं प्रवेद्य धने धान्यकलत्रपुत्र सौभाग्यसम्पदधिकास्त इहैव लोके कैलासशैलभुवने त्रिजगज्जनेत्रीं गौरीं निवेश्य कनकाचितरत्नपीठे नृत्यं विधातुममिवाञ्छति शूलपाणौ देवाः प्रदोषसमये नु भजन्ति सर्वे वाग्देवी धृतवल्लकी शतमुखो वेणुं दधत पद्मजस्ताल्लोन्निधकरो रमा भगवति गेयप्रयोगान्विता विष्णुः सान्द्रमृदङ्गवादन पटुरदेवा सामन्ता स्थिताः सेवन्ते तमनो प्रदोष समये देवं मृडानीपतिं गन्धर्वयक्षपते गोरगसिद्ध्यसाध्यां विद्याधरामर्वराप्सरसां गणाश्च
एने त्रिलोकनिलयाः सह भूतवर्गाः प्राप्ते प्रदोषसमये हरिपार्श्वसंस्थाम् अतः प्रदोषे शिव एक एव पूज्योऽथ नान्ये हरिपद्मजाद्याः तस्मिन् महेशे विधिने ज्यमाने सर्वे प्रसीदन्ति सुराधिनाथ एष ते तनयः पूर्वजन्मनि ब्राह्मणोत्तमः प्रतिग्रहैर्वयोनिर्नेन दानाद्यैषु कर्मभिः अतो दारिद्र्यमापन्नः पुत्रस्ते द्विजभामिनिः दद्योष परिहारार्थं शरणं यातु शङ्करं शरणं यातु शङ्करम् ॐ सत्यं ब्रवीमि परलोकहितं ब्रवीमि सारं ब्रवीम्युपनिषद्हृदयं ब्रवीमि संसारमुल्बणमसारमवाप्य जन्तोः सारोऽयमीश्वरपदाम्बुरुहस्य सेवा येनार्चयन्ते गिरिशं समये प्रदोषे येनार्चितं शिवमपि प्रणमन्ति चान्यम् एतत् कथां श्रुतिपुटैर्न पिबन्ति मूढास्ते जन्म जन्मसु भवन्ति नरादरिद्राम् एवै प्रदोषसमये परमेश्वरस्य कुर्वन्त्यनन्यमनुषो घ्रिसरोजपूजां नित्यं प्रवेद्य धनधान्यकलत्रपुत्र सौभाग्यसम्पदधिकास्तैहैव लोके कैलासशैलभुवने त्रिजगज्जनेत्रीं गौरीं निवेश्य कनकाचिद्रत्नपीठीं नृत्यं विधातुमविवाञ्छति शूलपाणौ देवाः प्रदोषसमये नु भजन्ति सर्वे वाग्देवी धृतवल्लकी शतमुखो वेणुं दधत पद्मजस्थालोन्निद्रकरो रमा भगवती गेया प्रगोन्विता विष्णु सान्द्रमृदङ्गवादनपटुर्देवाः समन्ताः स्थिताः सेवन्ते तमनो प्रदोषसमये देवं मृडानीपतिं गन्धर्वयक्षपतिगोरगसिद्ध्यसाध्या विद्याधरामरवराप्सरसां गणाश्च एने त्रिलोकनिलयाः सह भूतवर्गाः प्राप्ते प्रदोषसमये हरिपार्श्वसंस्थाम् अतः प्रदोषे शिव एक एव पूज्योऽथ नान्ये हरिपद्मजाद्यां तस्मिन् महेशे विधिने ज्यमाने सर्वे प्रसीदन्ति सुराधिनाथ एष ते तनयः पूर्वजन्मनि ब्राह्मणोत्तमः प्रतिर्ग्रहैर्वयोनिर्नेन दानाद्येषु कर्मभिः अतो दारिद्र्यमापन्नः पुत्रस्ते द्विजभामिनी दद्योष परिहारार्थं शरणं यातु शङ्करं शरणं यातु शङ्करम् ॐ सत्यं ब्रवीमि परलोकहितं ब्रवीमि सारं ब्रवीम्युपनिषद्हृदयं ब्रवीमि संसारमुल्बणमसारमवाप्य जन्तोः सारोऽयमीश्वरपदाम्बुरुहस्य सेवां येनार्चयन्ते गिरिशं समये प्रदोषे येनार्चितं शिवमपि प्रणमन्ति चान्ये एतत् कथां श्रुतिपुटैर्न पिबन्ति मूढास्ते जन्म जन्मसु भवन्ति नरादरिद्रा एवै प्रदोषसमये परमेश्वरस्यां कुर्वन्त्यनन्यमनसो घ्रिसरोजपूजां नित्यं प्रवेद्य धनधान्यकलत्रपुत्र सौभाग्यसम्पदधिकास्तैहैव लोके कैलासशैलभुवने त्रिजगज्जनेत्रीं गौरीं निवेश्य कनकाचिद्रत्नपीठे नृत्यं विधातुमभिवाञ्छति शूलपाणौ देवाः प्रदोषसमये नु भजन्ति सर्वे वाग्देवी धृतवल्लकी शतमुखो वेणुं दधते पद्मजस्थालोन्निद्रकरो रमा भगवती गेयप्रयोगान्विता
विष्णु सान्द्र मृदङ्गवादन पटुर देवाः सामन्ताः स्थिताः सेवन्ते तमनुप्रदोष समये देवं मृणानीपतिम् गन्धर्वयक्षपते गौरगसिद्धिसाध्या विद्याधरमर्वराप्सरसां गणाश्च ये नेत्रिलोकनिलयः सह भूतवर्गाः प्राप्ते प्रदोष समये हरिपार्श्वसंस्थाम् अतः प्रदोषे शिव एक एव पूज्योऽथ नान्ये हरिपद्मजाद्यां तस्मिन् महेशे विधिने ज्यमाने सर्वे प्रसीदन्ति सुराधिनाथ एष ते तनयः पूर्वजन्मनि ब्रह्मणोत्तमः प्रतिगृहैर्वयो निन्नेन दानाद्येषु कर्मभिः अतो दारिद्र्यमापन्नः पुत्रस्ते द्विजभामिने दद्योष परिहारार्थं शरणं यातु शङ्करम् ॐ इति श्री स्कन्दोक्तं प्रदोषस्तोत्राष्टकं सम्पूर्णम् ॐ श्री उमामहेश्वराभ्यां नमः।